हरिः ओम्। श्रीगुरुभ्यो नमः। These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Dashakam 90, Shloka 4. You are beyond the Trinity and are the Supreme Being. You are the essence of everything. The Shaivites also worship you as Shiva, following their own ways of worship as described. That too is truly just another form of you. There are many examples and proofs to support this truth. தசகம் 90, ஸ்லோகம் 4இன் எளிய அர்த்தம். நீயே திரிமூர்த்திகளுக்கும் அப்பாற்பட்டவன். பரம்பொருள் எல்லாவற்றிற்கும் சாரமாக இருப்பதும் நீயே. சைவர்களும் தங்கள் வழிபாட்டு முறைகளின்படி உன்னை சிவனாகவே வழிபடுகிறார்கள். அதுவும் உண்மையில் உனது மற்றொரு வடிவம்தான். இந்த உண்மைக்கு பல எடுத்துக்காட்டுகளும் சான்றுகளும் உள்ளன. അവിടുന്ന് ഈ തൃത്വത്തിന് അതീതനാണ്, പരമാത്മാവാണ്. നീ എല്ലാത്തിൻ്റെയും സത്തയാണ്. ശൈവരും നിന്നെ ശിവനായി ആരാധിക്കുന്നു. വിവരിച്ചിരിക്കുന്നത് പോലെ സ്വന്തം ആരാധനാ രീതികൾ അവർ പിന്തുടരുന്നു. അതും യഥാർത്ഥത്തിൽ നിന്റെ മറ്റൊരു രൂപം മാത്രമാണ്. ഈ സത്യത്തെ പിന്തുണയ്ക്കുന്നതിന് നിരവധി ഉദാഹരണങ്ങളും തെളിവുകളുമുണ്ട്. Sriman Narayaneeyam Dashakam 90 Shloka 4. तं च त्रिमूर्ति अतिगतं तं च त्रिमूर्त्यतिगतं तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां परपूरुषं त्वां परपूरुषं त्वां तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्व आत्मना अपि सर्वात्मनापि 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 खलु सर्वमयत्व हेतोः खलु सर्वमयत्व हेतोः खलु सर्वमयत्व हेतोः सर्वात्मनापि खलु सर्वमयत्व हेतोः सर्वात्मनापि खलु सर्वमयत्व हेतोः सर्वात्मनापि खलु सर्वमयत्व हेतोः तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्व हेतोः तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्व हेतोः तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्व हेतोः शंसन्ति उपासनविधौ शंसन्ति उपासनविधौ शंसन्त्युपासनविधौ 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 तत् अपि स्वतः तु तत् अपि स्वतः तु तदपि स्वतस्तु तदपि स्वतस्तु तदपि स्वतस्तु शंसन्त्युपासनाविधौ तदपि स्वतस्तु शंसन्त्युपासनाविधौ तदपि स्वतस्तु शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वत् रूपम् इति अतिदृढं त्वत् रूपम् इति अतिदृढं त्वद्रूपमित्यतिदृढं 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 बहुनः प्रमाणं बहुनः प्रमाणं बहुनः प्रमाणं बहुनः प्रमाणं त्वद्रूपमित्यतिदृढं बहुनः प्रमाणं त्वद्रूपमित्यतिदृढं बहुनः प्रमाणं त्वद्रूपमित्यतिदृढं बहुनः प्रमाणं त्वद्रूपमित्यतिदृढं बहुनः प्रमाणं। शंसत्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः। शंसन्त्युपासनाविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्।